भो देव संसार अनेक जन्म कृतं पापां स्मरणेन विनश्यति। ॐ मङ्गलं भगवान् विष्णुः, मङ्गलं गरुडध्वजः, मङ्गलं पुण्डरीकाक्षः, मङ्गलाय तनो हरिः। देवलग्नं सुदिनं तदेव, ताराबलं चन्द्रबलं तदेव, विद्याबलं दैवबलं तदेव, लक्ष्मीपदे ते युगं स्मरामि। ॐ भगवते भैरवाय नमः। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। प्रक्षालनं गोविन्दाय नमो। ॐ पृथिवीति मन्त्रस्य मेरुपीठर्षिहेतुकलं कुर्मो देवता आसने विनियोगः। पृथिवी त्वया ददा लोका, देवी त्वं कृष्णादिदा संधारे मां देवी। ऊर्ध्वकेशिविरूपाक्षे मांसशोणितभोजने तिष्ठदेवि शिखामध्ये चामुण्डे चापराजिते केशरङ्गमाहाय कलदान्तरहरोपमां भैरवाय नमस्तुभ्यं। क्षेत्राधिपतये श्रीभैरवाय नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः, गुरु साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ आद्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्मा शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यतो यतः समीहते ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः वसुभ्यः सुशान्तिर्भवतु। श्रीमन्नारायणाभ्यां लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। लक्ष्मीपुरन्दराभ्यां नमः। मातापितृगणेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। विश्वे ब्रह्मानन्दं दण्डपाणिं भैरवं वन्दे आदिगुहा गङ्गा भवानी परिगणिका मङ्गलमहाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव। विनायकं ब्रह्माणं ब्रह्मविष्णु महेन्द्र सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। मङ्गलमूर्तये एतत् कर्म प्रधान देवताभ्यो नमः। सङ्कल्पः ॐ नमः पुराण पुरुषोत्तमाय। हर हर महादेव, जय जय विश्वनाथ। स्वागत अभिनंदन मित्रों, काशी हसन फाउंडेशन के माध्यम से आयोजित कालाष्टमी महापूजा में आप सभी का स्वागत एवं अभिनंदन है। इस आयोजन में समुपस्थित सभी यजमान गणों के नाम गोत्र आदि से संकल्प पूर्वक इस जपानुष्ठान पूर्वक अष्टकादि पाठ, कवच पाठ सहित होमादि कर्म का लाइव प्रसारण आप सब देखेंगे और भगवान के इस दिव्य पूजा उपक्रम में सर्वप्रथम आप सभी के समक्ष आप सभी के नाम गोत्र आदि का उच्चारण होने जा रहा है। ध्यान पूर्वक श्रवण करेंगे, अपने नाम गोत्र आदि का उच्चारण स्वयं भी करेंगे और श्री काल भैरव भगवान के श्री चरणों में अपनी प्रार्थना समर्पित करेंगे। हरि ओम। विष्णु विष्णु विष्णु। श्रीमद्भगवतो महापुरुषस्य विष्णोः राज्ञया प्रवर्तमानस्य अद्य श्री ब्रह्मणो द्वितीयपरार्धे विष्णुपदे श्री श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भूर्लोके भारतवर्षे भरतखण्डे आर्यावर्तैकदेशे अविमुक्त वाराणसी क्षेत्रे आनंदवने महाश्मशाने गौरी मुखे त्रिगण्डक विराजिते भागीरथ्याः पश्चिमे दिग्भागे विक्रमशके बौद्धावतारे प्रभवादि संवत्सराणां मध्ये वर्तमाने व्यावहारिके कालयुक्तनामावृत संवत्सरे श्री सूर्य दक्षिणायने महामांगल्य प्रथमासानां मासोत्तमे मासे पुण्य पवित्रतमे मासे शुभे आश्विन मासे कृष्णे पक्षे कृष्णपक्षी अद्य अष्टम्यां शुभ पुण्य पर्वणि तिथौ वासरः वासरोऽस्तु अद्य सूर्यवासरान्वितायाम् एवं विधिग्रह गुणगण विशेषण विशिष्टायां पुण्यायां सौ श्रीमान् श्रीमतः कश्यप गोत्रोद्भवस्य देवांश भानुशाली नामधेयस्य भावना भानुशाली नामधेयस्य यजमानस्य वैश्यता गोत्रोद्भवस्य पंकज एवं चरिता समेतस्य सकुटुम्बस्य सपरिवारस्य वत्स गोत्रोद्भवस्य विश्वजीत प्रताप सिंह नामधेयस्य यजमानस्य सकुटुम्बस्य सपरिवारस्य शाण्डिल्य गोत्रस्य राजदेसाई नामधेयस्य यजमानस्य सकुटुम्बस्य सपरिवारस्य शाण्डिल्य गोत्रोद्भवस्य विनीत त्रिपाठी सकुटुम्बस्य सपरिवार यशस्विनी एवं आराध्या समेतस्य सकुटुम्बस्य परिवारस्य कश्यप गोत्रोद्भवस्य दर्शिनी कश्यप देसाई कश्यप सत्यकाम देसाई सकुटुम्ब सपरिवारस्य कश्यप गोत्रोद्भवस्य संदीप राय अदिति मुखर्जी सकुटुम्बस्य सपरिवारस्य यजमानस्य वशिष्ठ गोत्रोद्भवस्य कंचन चतुर्वेदी नामधेयस्य यजमानस्य भारद्वाज गोत्रोद्भवस्य कुणाल मिश्रा नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य आकृति प्रवीण राज पंजवानी नामधेयस्य यजमानस्य। पाराशर गोत्रोद्भवस्य विनम्र वर्वे नामधेयस्य यजमानस्य कौशिक गोत्रोद्भवस्य नागनाथ दहले नामधेयस्य यजमानस्य भारद्वाज गोत्रोद्भवस्य अनन्या चौधरी सप्तर्षि चौधरी नामधेयस्य यजमानस्य शवनाकाश गोत्रोद्भवस्य श्रीनिधि नामधेयस्य यजमानस्य वत्स गोत्रोद्भवस्य प्रियंका राय हुसैन नामधेयस्य यजमानस्य सकुटुम्ब परिवारस्य कश्यप गोत्रोद्भवस्य शैलेन्द्र श्रीनोय नामधेयस्य यजमानस्य सकुटुम्ब परिवारस्य कश्यप गोत्रोद्भवस्य अंशुमान हुई नामधेयस्य यजमानस्य वत्सव गोत्रोद्भवस्य गायत्री घोषाल रुद्र घोषाल नामधेयस्य यजमानस्य अत्रि गोत्रोद्भवस्य अक्षय भान तन्नु नामधेयस्य यजमानस्य अत्रि गोत्रोद्भवस्य आशीष पाटिल आशालता पाटिल सकुटुंब सपरिवारस्य कश्यप गोत्रस्य अमन मिनोचा संतोषी मिनोचा नामधेयस्य यजमानस्य कृष्णात्रय गोत्रोद्भवस्य तृष्णा पहाड़ी नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य शमिका कुट्टप्पा स्वाति नक्षत्र जातस्य तुला राशेः कश्यप गोत्रोद्भवस्य अश्विन मेनन करणदेव मेनन नामधेयस्य यजमानस्य भारद्वाज गोत्रस्य पार्थ सालोदकर मिलिंद सालोदकर नामधेयस्य यजमानस्य सवर्ण गोत्रस्य दुर्गेश पांडे नामधेयस्य यजमानस्य कोडुला गोत्रस्य सत्यम रेड्डी सरसानी वीणा कुमारी गद्दाम नामधेयस्य यजमानस्य भारद्वाज गोत्रस्य योगेश कुमार नौटियाल सुचि नौटियाल नामधेयस्य यजमानस्य शांडिल्य गोत्रस्य अमित मिश्रा पल्लवी मिश्रा नामधेयस्य यजमानस्य जनक महर्षि गोत्रस्य धीमहि वसुसेन नामधेयस्य यजमानस्य मधुरा वसु नामधेयस्य यजमानस्य शिखा सेन नामधेयस्य यजमानस्य अमल कुमार सेन नामधेयस्य यजमानस्य कुणाल सेन नामधेयस्य यजमानस्य कश्यप गोत्रस्य एस रमेश नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य मुकेश कुमार दिव्या पारकर नामधेयस्य यजमानस्य भारद्वाज गोत्रस्य निखिल शर्मा नामधेयस्य यजमानस्य शिव गोत्रोद्भवस्य जे परमेश्वरप्पा और एवं परिवारस्य यजमानस्य कश्यप गोत्रोद्भवस्य सखाराम विठ्ठल गोले महेश सखाराम गोले नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य सोनाली संजीव अंगोलकर सकुटुंब सपरिवारस्य यजमानस्य कौशिका गोत्रस्य are Gauri Shankar नामधेयस्य यजमानस्य सकुटुंब सपरिवारस्य कौंडिन्य गोत्रस्य वेंकटेश गुंडा आरवी सिधिक्षा सकुटुंब सपरिवारस्य कश्यप गोत्रस्य हितेश सैनी सकुटुंब सपरिवारस्य कौशल गोत्रस्य नितिन चोपड़ा सकुटुंब सपरिवारस्य शांडिल्य गोत्रस्य राहुल राणा सकुटुंब सपरिवारस्य सावर्णी गोत्रोद्भवस्य जागृति पांडे सुभाषिनी पांडे नामधेयस्य यजमानस्य वशिष्ठपाल गोत्रस्य देवी स्वप्ना नामधेयस्य यजमानस्य कश्यप गोत्रस्य वोल्लुरु साई अनसूया श्रावणी नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य प्रियंका अभिषेक श्रीवास्तव निवान रीवा श्रीवास्तव नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य सोनी एस्लावत नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य कौशिक प्रणंक नामधेयस्य यजमानस्य अत्रि गोत्रोद्भवस्य जया उदयराज यादव नामधेयस्य यजमानस्य उदयराज यादव एवं परिवारस्य यजमानस्य कश्यप गोत्रोद्भवस्य मेघा नायर अविन रुद्र थम्पी नामधेयस्य यजमानस्य कश्यप गोत्रस्य शिवांश दास सकुटुम्बस्य परिवारस्य भारद्वाज गोत्रस्य अनन्या चौधरी सप्तर्षि चौधरी नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य अभिनंद सुब्रमण्यम रमाशंकर शिवानी रमाशंकर नामधेयस्य यजमानस्य अच्युतानंद गोत्रस्य वैष्णवी प्रीतिमयी देवी दासी नामधेयस्य यजमानस्य कश्यप गोत्रस्य स्मिता विमल जोशी नामधेयस्य यजमानस्य भारद्वाज गोत्रस्य प्रभा तिवारी नामधेयस्य यजमानस्य तुड्डू पुनुरोल्ला गोत्रोद्भवस्य केशावर्धन रेड्डी नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य पार्थसारथी नामधेयस्य यजमानस्य अनुराधा नक्षत्र जातायाः वृश्चिक राशेः प्रियंका नाइक नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य देवकुमार ध्रुव नामधेयस्य यजमानस्य बटवारा गोत्रस्य दीपेश बटवारा नामधेयस्य यजमानस्य वशिष्ठ गोत्रस्य भाग्यश्री बिलवा साठे नामधेयस्य यजमानस्य कश्यप गोत्रस्य रवि नाइक नामधेयस्य यजमानस्य शिव गोत्रोद्भवस्य सरवण कुमार मेईवोलू वीर सरवण नामधेयस्य यजमानस्य तंबोली गोत्रस्य ऋतिक नामधेयस्य यजमानस्य संजीव कुमार नामधेयस्य यजमानस्य अगस्त्य गोत्रोद्भवस्य विशाल और विकास देशमुख नाम ध्येयस्य यजमानस्य, विमल देशमुख नाम ध्येयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य अर्णव चटर्जी नाम ध्येयस्य यजमानस्य, इशिता चटर्जी नाम ध्येयस्य यजमानस्य, मानस गोत्रस्य मनाली दत्ता दुबे, अर्जुन दुबे नाम ध्येयस्य यजमानस्य, गुणवाल गोत्रस्य शिवाशीष गुणवाल नाम ध्येयस्य यजमानस्य, वशिष्ठ गोत्रोद्भवस्य अमित वादिया नाम ध्येयस्य यजमानस्य, कौंडिन्या गोत्रोद्भवस्य श्रीपति शेषन निर्मला श्रीपति नाम ध्येयस्य यजमानस्य, कौंडिन्या गोत्रस्य शिव संजीवी श्रीपति नाम ध्येयस्य यजमानस्य, शिव गोत्रोद्भवस्य शिवशेखरन भानुमती धनशेखरन नामधेयस्य, धनशेखरन भानुमती धनशेखरन नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य शुभम प्रसाद नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य जसवीर कौर वजिंदर कौर नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य विठ्ठल कबड़े नामधेयस्य यजमानस्य, नंदिनी मेहर नामधेयस्य यजमानस्य, अजगर गोत्रोद्भवस्य राहुल महतो अंकित कुमार नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य एकाक्ष अमृत नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य शिवांगी राज सिन्हा नामधेयस्य यजमानस्य, उषा सिन्हा नामधेयस्य यजमानस्य, कौशल गोत्रोद्भवस्य तनु सहगल नामधेयस्य यजमानस्य, पंकज सहगल नामधेयस्य यजमानस्य, शांडिल्या गोत्रोद्भवस्य सोम घोष नामधेयस्य यजमानस्य, जीवरिया गोत्रोद्भवस्य अंकुर जैन नामधेयस्य यजमानस्य, झरना वार्ष्णेय नामधेयस्य यजमानस्य, भारद्वाज गोत्रोद्भवस्य राघव पुराणिक नामधेयस्य यजमानस्य, वशिष्ठ गोत्रोद्भवस्य आदित्य अनिल सराफ नामधेयस्य यजमानस्य, अस्माकं सहकुटुम्बानां सहपरिवाराणाम् आयुक्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुष्य आरोग्यता अभिवृद्ध्यर्थं समस्त मनोवांछा फल सिद्ध्यर्थं कालभैरव देवता सुप्रसन्नता संसिद्ध्यर्थं कालभैरव मंत्रपाठ ब्राह्मणैः सहाय नद्यमहंकारयिष्ये। ओम जाग्रतो ज्योतिघां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। संकल्प सिद्धिरस्तु, संकल्प सिद्धिरस्तु, सिद्धिर्भवतु संकल्पः। बाबा श्री काल भैरव की प्रीति के हेतु किए जाने वाले आज के इस अनुष्ठान उपक्रम में काल भैरव के कार्यसिद्धि महामंत्र जप पूजा में भाग ले रहे सभी यजमान गणों के नाम गोत्रादि का उच्चारण होने जा रहा है। ध्यान पूर्वक श्रवण करेंगे। ओम अध्यात् पूर्वोच्चारित एवं विधिग्रह गुणगण विशेषण विशिष्टायां पुण्यायां सौ श्रीमां श्रीमतः भारद्वाज गोत्रोद्भवस्य गणेश कृष्णन नामधेयस्य आरुषि गणेश आदित्य गणेश नामधेयस्य यजमानस्य, कौंडिल गोत्रोद्भवस्य प्रिया ठाकुर अजीत मिश्रा प्रिया ठाकुर नामधेयस्य यजमानस्य, वशिष्ठ गोत्रोद्भवस्य सुनील कुमार शर्मा नामधेयस्य यजमानस्य, अत्रे गोत्रोद्भवस्य तुषार किशोर जाधव नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य कौस्तुभ रविंद्र जोशी निविता रविंद्र जोशी नामधेयस्य यजमानस्य, रविंद्र राजेश जोशी नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य प्रतीक रमेश वारली मृदुला प्रतीक वारली अथरेया प्रतीक वारली नामधेयस्य यजमानस्य, गर्ग गोत्रोद्भवस्य करण कुमार अग्रवाल नामधेयस्य यजमानस्य, खास्याप गोत्रोद्भवस्य पराग अशोक राठौड़ माधुरी पराग राठौड़ नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य तुष्टि ठक्कर यश शाह नामधेयस्य यजमानस्य, कश्यप गोत्रोद्भवस्य शांतनु घोष अंजना घोष पौशाली घोष नामधेयस्य यजमानस्य, मोटगोलो गोत्रोद्भवस्य सृजन दास गुप्ता मौसमी दास गुप्ता नामधेयस्य यजमानस्य, अथरेया गोत्रोद्भवस्य सुषमा मणिकोंडा नामधेयस्य यजमानस्य, प्रद्युम्ना कोंडराजू अनिरुद्ध अनन्या नामधेयवती समेतस्य सकुटुंब सपरिवारस्य, शांडिल्य गोत्रोद्भवस्य सौरा बागची नामधेयस्य यजमानस्य, श्रेया बागची नामधेयस्य यजमानस्य सकुटुंब सपरिवारस्य, सौकालिन्या गोत्रोद्भवस्य शुभ्रा घोष नामधेयवती यजमानस्य सकुटुंब सपरिवारस्य, कश्यप गोत्रोद्भवस्य कश्यप गोत्रोद्भवस्य रौनक विश्वास ऋतिक विश्वास रुद्रांश विश्वास नामधेयस्य यजमानस्य, माधुरी विश्वास समेतस्य शोभन विश्वास झेलम कविराज विश्वास और विश्वास परिवारस्य सकुटुंबस्थ परिवारस्य, कश्यप गोत्रोद्भवस्य पूर्णिमा दयाल आरुषि दयाल एली दयाल नामधेयस्य यजमानस्य सकुटुम्बस्य परिवारस्य भारद्वाज गोत्रधोस्य ईश्वर सत्य पवन राजेश नामधेयस्य यजमानस्य सकुटुम्बस्य परिवारस्य कश्यप गोत्रधोस्य मंजीत कुमार नामधेयस्य यजमानस्य सकुटुम्बस्य सपरिवारस्य वत्स गोत्रधोस्य गरिमा तिवारी वत्स गोत्रस्य अरुण कुमार तिवारी वत्स गोत्रोद्भवस्य रीता तिवारी वत्स गोत्रोद्भवस्य सकुटुम्बस्य परिवारस्य कश्यप गोत्रोद्भवस्य प्रिया सक्सेना कनव गोत्रोद्भवस्य अनुभव टुनकैत नामधेयस्य यजमानस्य पोकाला गोत्रोद्भवस्य शिवेश कुमार सुमन चंद्रकला हृदयेशा हृदयेजा समेतस्य सकुटुम्बस्य सपरिवारस्य क्रतु गोत्रोद्भवस्य वेंकटेश तुकप्पा मैनल्ली नामधेयस्य यजमानस्य सकुटुम्बस्य सपरिवारस्य कश्यप गोत्रोद्भवस्य मौनिक अक्षतराज मनीषा सकुटुम्बस्य सपरिवारस्य कश्यप गोत्रोद्भवस्य चेतन जोगिया महेश्वरी चेतन जोगिया यश्चेतन जोगिया नामधेयस्य यजमानस्य शाण्डिल्य गोत्रोद्भवस्य अनुष्का तिवारी नामधेयस्य यजमानस्य सकुटुम्बस्य परिवारस्य शाण्डिल्या गोत्रोद्भवस्य देवशुभम बनर्जी नामधेयस्य यजमानस्य शिवगोत्रोद्भवस्य बसवराजु बीके नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य गौरव सिंह नामधेयस्य यजमानस्य सकुटुम्बस्य परिवारस्य पेरेण्डाला गोत्रोद्भवस्य हरीश आदिलक्ष्मी दीपा लक्ष्मी नामधेयस्य यजमानस्य भुरगुड़े गोत्रोद्भवस्य हिमालय सिंह नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य प्रियंका अभिषेक श्रीवास्तव निवान एवं रीवा श्रीवास्तव नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य सोनिया चौधरी प्रदीप चौधरी तुषार चौधरी नामधेयस्य यजमानस्य जनकुला गोत्रोद्भवस्य रमेश कुमार बाबू मर्री नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य हर्ष किशोर कुमार सोनी किशोर कुमार ए सोनी दुकान का नाम श्रीजी ज्वेलर्स नामधेयस्य यजमानस्य सकुटुम्बस्य परिवारस्य कश्यप गोत्रोद्भवस्य ऐश्वर्या बंदोपाध्याय नामधेयस्य यजमानस्य साबोर्णी गोत्रोद्भवस्य असित चक्रवर्ती नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य उषा किरण मदारी नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य सुभाष BR Bhosekar आशीष सुभाष भोसेकर नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य आशीष एस भोसेकर नामधेयस्य सुभाष बी भोसेकर नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य कश्यप दान अश्विन कुमार गढ़वी नामधेयस्य यजमानस्य वत्स्या गोत्रोद्भवस्य आकाश सिन्हा नामधेयस्य यजमानस्य भारद्वाज गोत्रोद्भवस्य सुरेश चंद्र नारायण भाई उपाध्याय नामधेयस्य यजमानस्य सिंगला गोत्रोद्भवस्य अनुराग नामधेयस्य यजमानस्य कौशिक गोत्रोद्भवस्य उदय शेनकर पोटनुरु नामधेयस्य यजमानस्य विजय भरणी शेनकर पोटनुरु नामधेयस्य यजमानस्य चेतना शंकर पोटनुरु नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य सातनी माधवन हरेश कुमार नामधेय सतानी माधवन हरेश कुमार नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य विकास खत्री नामधेयस्य यजमानस्य अस्माकं सहकुटुम्बानां सहपरिवाराणाम् आयुक्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुष्य आरोग्यता अभिवृद्ध्यर्थं समस्त मनोवांछा फलसिद्ध्यर्थं कालभैरव देवता सुप्रसन्नता संसिद्धिपूर्वक मम समस्त कार्याणां सिद्ध्यर्थं कालभैरव सिद्धि महामंत्र जप ब्राह्मणैः सहाय नद्यमहंकारयिष्ये। ओम जाग्रतो दूरमुदैति दैवान्तालो सुप्तस्य तथैवैति। संकल्प सिद्धिरस्तु सिद्धिर्भवतु। संकल्पः। काल भैरव भगवान की प्रीति के हेतु तंत्र युक्त काल भैरव होमम में सम्मिलित हो रहे सभी यजमान गणों के नाम गोत्रादि का संकल्प विनियोग हो रहा है। ध्यान पूर्वक श्रवण करेंगे और संकल्प धारण करते हुए काल भैरव भगवान के श्री चरणों में अपनी हाजिरी अवश्य लगाएंगे। ओम विष्णुर विष्णुर विष्णुवत्यात् पूर्वोच्चारि देवं विधिग्रह गुणगण विशेषण विशिष्टायां पुण्यायां तिथौ श्रीमां श्रीमतः कश्यप गोत्रोद्भवस्य लोकेश रत्नाकर भोसले नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य धारा विक्रांत गाला विक्रांत रमेश गाला युवेन विक्रांत गाला नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य वशिष्ठ गोत्रोद्भवस्य स्पर्श वशिष्ठ तूलिका वशिष्ठ इंगलेश वशिष्ठ नामधेय सकुटुंब सपरिवारस्य परमानंद गोत्रोद्भवस्य राजकुमार एस निरूपा शेखर ध्रुवनाथ राज धृतिका राज सकुटुंबस्य सपरिवारस्य। अत्रि गोत्रोद्भवस्य आशुतोष जोशी नामधेयस्य यजमानस्य सकुटुम्बस्य सपरिवारस्य अत्रि गोत्रोद्भवस्य आशुतोष जोशी नामधेयस्य यजमानस्य आशुतोष जोशी नामधेयस्य यजमानस्य विष्णुगोत्रोद्भवस्य नंदन एम नामधेयस्य यजमानस्य मित्तलगोत्रस्य चयन मित्तल नामधेयस्य यजमानस्य अरविंद मित्तल नामधेयस्य यजमानस्य श्रुति मित्तल नामधेयस्य यजमानस्य राजकुमार मित्तल नामधेयस्य यजमानस्य वस्य गोत्रोद्भवस्य अर्पित मिश्रा योगेश मिश्रा नामधेयस्य यजमानस्य शाण्डिल्य गोत्रस्य सर्वेन्दु बंदोपाध्याय हिमपात नामधेयस्य रिंगबंधोपाध्याय ऋगबंधोपाध्याय गोमेद नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य वंदना रत्नकांत भोसले नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य रत्नमाला विनाश पवार नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य कौशिक दास नामधेयस्य यजमानस्य सुधर्मा गोत्रोद्भवस्य तेजस एस के नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य मेघा नायर नामधेयस्य यजमानस्य अभिनरुद्रथम्पी नामधेयस्य यजमानस्य नक्षत्र मृगशिरा नक्षत्र जातस्य जाचरी केपेल नामधेयस्य यजमानस्य अस्माकं सहकुटुम्बानां सहपरिवाराणाम् आजुक्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुष्य आरोग्यताभिवृद्ध्यर्थं समस्त मनोवाञ्छा फलसिद्ध्यर्थं कालभैरव देवता सुप्रीतये कालभैरवस्य तन्त्रयुक्त होमादि कर्म ब्राह्मणैः सहायेन अद्य महङ्कारयिष्ये। भगवान श्री काल भैरव जी के पूजन उपक्रम में सभी पूजाओं में भाग ले रहे हमारे यजमानगण, आप सभी का नाम गोत्रोच्चारण हो रहा है, जिन्होंने अष्टक पाठ, कवच पाठ तथा कार्य सिद्धि जप सहित तंत्रयुक्त होम पूजा में भाग ले रखा है। आप सभी के नाम गोत्र उच्चारण पूर्वक संकल्प धारण करने हेतु ब्राह्मण देवता हाथ में जल अक्षत द्रव्यादि धारण कर चुके हैं। ओम विष्णुर विष्णुर विष्णु अद्यात् पूर्वोच्चारित एवं विधिग्रह गुणगण विशेषण विशिष्टायां पुण्यायां तथौ श्रीमां श्रीमतः पिप्पलाद गोत्रोद्भवस्य पारुल पटेल नामधेयस्य यजमानस्य सकुटुम्बस्य सपरिवारस्य शाण्डिल्य गोत्रोद्भवस्य doctor S Venkateshwar, doctor Sushma Dikshit, Rudra Dikshit, Agastya Dikshit सकुटुम्बस्य सपरिवारस्य कश्यप गोत्रस्य अंगिता डोगरे, बनी डोगरे, शैलदेवी सिंह सकुटुम्बस्य सपरिवारस्य गौतम गोत्रस्य कर्ण चतुर्वेदी, देवना शर्मा, अशोक कुमार चतुर्वेदी, सरोज चतुर्वेदी सकुटुम्बस्य सपरिवारस्य कौंडिन्य वशिष्ठ गोत्रोद्भवस्य अपर्णा गिरीश जोईस, गिरीश सुब्रमण्यम जोईस, सदानंद गजानन पित्रे, प्रजाक्ता विनोद मम दयाल, विनोद विठल मम दयाल, कुमार गोपाल आनंद विनोद मम दयाल सकुटुम्बस्य सपरिवारस्य कश्यप गोत्रोद्भवस्य सुनील कुमार सिंह सकुटुम्बस्य सपरिवारस्य कश्यप गोत्रस्य अभिजीत सुरेश नार्वेकर नामधेयस्य सकुटुम्बस्य सपरिवारस्य कश्यप गोत्रोद्भवस्य शरावती करमुद्दी नामधेयस्य यजमानस्य सकुटुम्बस्य सपरिवारस्य थल्लूरी गोत्रोद्भवस्य सुब्बारमय्या पोटरु, सुमती पोटरु, जगदीश पोटरु, मोनिका पोटरु नामधेयस्य अश्रिता पोटरु, गणेश पोटरु, लौक्य पोटरु सकुटुम्बस्य परिवारस्य हरिदासा गोत्रोद्भवस्य वेंकट अरुण कुमार तुम्मलपल्ली, भारती जयवर्धन श्रीकर, वैष्णव श्री कार्तिकेय सकुटुम्बस्य परिवारस्य वशिष्ठ गोत्रोद्भवस्य रोहन किशोर मांडले, संपदा रोहन मांडले, सायशा रोहन मांडले, उज्ज्वला किशोर मांडले, किशोर मांडले सकुटुम्बस्य परिवारस्य गर्ग गोत्रोद्भवस्य शिवी सुहाने सकुटुम्बस्य परिवारस्य पाराशर गोत्रोद्भवस्य सौम्या पंड्या सकुटुम्बस्य सपरिवारस्य उपमन्यु गोत्रस्य रोहित वाजपेयी सकुटुम्बस्य सपरिवारस्य नगा गोत्रस्य शैलेश बेहरा सुमिता शा नामधेयस्य सकुटुम्बस्य सपरिवारस्य शिव गोत्रस्य त्रिणा एवं पाल परसाड नामधेयस्य सकुटुम्बस्य सपरिवारस्य कश्यप गोत्रस्य पराशर गोत्रोद्भवस्य वाडीवाला एवं सावंत परिवारस्य सकुटुम्बस्य सपरिवारस्य शांडिल्य गोत्रस्य अभिषेक आनंद कुमारी रोजी श्रव्या झा संजय कुमार झा कल्पना कुमारी सकुटुंब सपरिवारस्य पवार गोत्रस्य हेमराज सैनी सरोज सैनी अनिता सैनी विशाल सैनी मनीषा सैनी शशि सैनी सकुटुंब सपरिवारस्य गर्ग गोत्रोद्भवस्य गीता प्रभु अक्षरा प्रभु आराध्या प्रभु सकुटुंब सपरिवारस्य वचसो वसचोप गोत्रोद्भवस्य देवाशीष नंदी रीता नंदी जयावती नंदी रूपाली नंदी तेजश्री अहेर सकुटुंब सपरिवारस्य शिवगोत्रस्य आशीष देवनाथ अमर देवनाथ अनिमा देवनाथ सकुटुंब सपरिवारस्य भारद्वाज गोत्रस्य सुदीप भट्टाचार्य जी अन्वेषा भट्टाचार्य जी शिवांगो भट्टाचार्य जी सकुटुंब सपरिवारस्य कश्यप गोत्रस्य यतीन मनोहर करवीर दुर्गेश मनोहर करवीर सकुटुंब सपरिवारस्य कश्यप गोत्रस्य भवनिका पांचाल सकुटुंब सपरिवारस्य अलिम्बन गोत्रस्य ताराशंकर बनिक निवेदिता बनिक जयंती बनिक सोमनाथ बनिक सकुटुंब सपरिवारस्य अनिगीर गोत्रोद्भवस्य एस.के. राजन्ना कनकम्मा शमांत स्नेहा विष्णु सकुटुंब सपरिवारस्य कश्यप गोत्रस्य प्रियन रुघानी हेतल रुघानी सकुटुंब सपरिवारस्य कश्यप गोत्रस्य रत्नम धावेजी गृहस्थ शशिधर धावेजी पुत्र स्वर्गीय रोजा लक्ष्मी पत्नी स्वर्गीय राक्षी पालतू स्वान सकुटुंब सपरिवारस्य भारद्वाज गोत्रस्य देवेंद्र शर्मा सकुटुंब सपरिवारस्य कश्यपसा गोत्रस्य अर्चना वैष्णवी सुरेंद्र शर्मा मिन्नी नामधेयस्य सकुटुंब सपरिवारस्य कौंडिन्या गोत्रस्य कौशलेंद्र मिश्रा सकुटुंब सपरिवारस्य कौंडिन्या गोत्रस्य कौशलेंद्र मिश्रा सकुटुंब सपरिवारस्य भारद्वाज गोत्रस्य सचिन सुरेंद्र दुबे सकुटुंब सपरिवारस्य उपमन्यु गोत्रस्य मधु शर्मा अन्नु शर्मा कौंडिल्य गोत्रस्य ई अर्चना अनिल चक्रवर्ती आकांक्ष केया सकुटुंब सपरिवारस्य काशा गोत्रस्य शशांक कोंडा सकुटुंब सपरिवारस्य गर्ग गोत्रस्य अजीत शुक्ला रंगनाथ शुक्ला मयंती शुक्ला दीपिका शुक्ला अंशिका शुक्ला सकुटुंब सपरिवारस्य कश्यप गोत्रस्य अहान कटारा सकुटुंब सपरिवारस्य संस्कृति गोत्रस्य बलराम सृजनानी बालाशंकर अय्यर अमे अय्यर ललिता सकुटुंब सपरिवारस्य शिवगोत्रस्य सरस्वती विनोद विष्णुप्रिय विनोद विष्णुवर्धन are Vinod Kumar मिलन सकुटुंब सपरिवारस्य कश्यप गोत्रस्य आर्यन मोहन मेनन प्रीति नायर आदित्य मोहन मेनन राजलक्ष्मी नायर प्रिया नायर सकुटुंब सपरिवारस्य कौशिक गोत्रस्य राहुल नारायण सकुटुंब सपरिवारस्य गौतम गोत्रस्य माता पिता विनोद ज्योति स्वर्गे रूपेश राशि मेष नक्षत्री भरणी पत्नी पूर्वा राशि मिथुन नक्षत्र आद्रा बेटी तनया राशि धनु नक्षत्र पूर्वाषाढ़ा सकुटुंब सपरिवारस्य अस्माकं सह कुटुंबानां सह परिवाराणां आयुक्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुष्य आरोग्यता अभिवृद्ध्यर्थं समस्त मनोवांछा फल सिद्ध्यर्थं सकल मनोरथ सिद्धये श्री काल भैरव देवता सुप्रीतये अद्य शुभे शोभने मुहूर्ते अष्टकपाठ सहित महामंत्र जप कार्यसिद्धि मंत्र जप पूर्वक तंत्रयुक्त होमादि कर्म ब्राह्मणैः सहायेन अद्य महंकारयिष्ये। ओम जाग्रतो दूरमुदयति दैवं तदु सुतस्य तथैवैति ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु। काल भैरव जी की 12 मास महीने में 12 बार जो अष्टमी की पूजा होती है, इस पूजा में 12 महीने के लिए जिन्होंने पार्टिसिपेट किया है ऐसे भक्तों के नाम गोत्र उच्चारित हो रहे हैं। आप लोगों के नाम गोत्र प्रति पूजा में उच्चारित होते हुए यह पूजा आपकी भगवान भैरवनाथ को निवेदित होगी। अद्यात् पूर्वोच्चायदेवं विधिग्रह गुणगण विशेषण विशिष्टायां पुण्यायां तिथौ श्रीमान् श्रीमतः शीतल कश्यप गोत्रोद्भवस्य अभिषेक सैनी नामधेयस्य यजमानस्य सकुटुम्बस्य सपरिवारस्य मार्कंडेय विधुऋषि गोत्रोद्भवस्य सत्यनारायण सुनंदा अखिल निखिल नामधेयस्य यजमानस्य देवान्या गोत्रस्य भाविक राणा नामधेयस्य सकुटुम्बस्य सपरिवारस्य अस्माकं सहकुटुम्बानां सहपरिवाराणाम् आयुक्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुष्यारोग्यताभिवृद्ध्यर्थं समस्त मनोवांछा फल सिद्ध्यर्थं कालभैरव देवता सुप्रीतये काशी अर्चन फाउंडेशन नामधेय संस्था द्वारा यथा काल समये कालभैरवस्यार्चना ब्राह्मणैः सहायेन कारयिष्ये। ओम जाग्रतो दूर संकल्प सिद्धिरस्तो सिद्धिर्भवतु संकल्पाः। महागणपतिं आवाहनं कलशे कलशाराधन पूर्वक गणेशाम्बिकयोः पूजनं च करिष्ये। ओम मा गणानां गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधामा त्वमजासि गर्भधाम मा भूर्भुवः स्वः गणपतये नमः। गणपतिं आवाहयामि। ओम अम्बे अम्बिके अम्बालिके नमः नयति गजना ओम भूर्भुवः स्वः गौर्यै नमः। गौरीं आवाहयामि। ओम मनोजोदुर्गदामादय सुप्रतिष्ठिते वरदे भवेत्। गणेशाम्बिकाभ्यां नमः। सर्वोपचारार्थे गन्धाधरपुष्पाणि। ओम महिद्यौः पृथिवी च नैमं यजाम्य विशदां मा विवृतानो भरीमभिः ओषधयः समवदन्त सोमेन धाराज्याय त्वयि कृणोति ब्राह्मणतको आदिग्रहं कलितं मय्यविजन् बिन्दवः पुनरोर्जानि व्रतसदानः सहस्रानुचोरुधारा पयस्वती पुनर्भावितादेहि वरुणजोतं वनमधिवरुणजोतं भजनितो वरुणदेव अस्मिन् साङ्गं सपरिवारं सायुधं सदपिकं आवाहयामि स्थापयामि अपामदहे वरुणाय नमः। ॐ कलशस्य मुखे विष्णो कण्ठे रुद्रसमादितः मौले वज्रजितो ब्रह्मा मध्ये मातृगणासुतः उभ्यौ सागरः सप्ता सप्तति वाजपेदरी अग्नि गोमति चैव चन्द्रभागा सरस्वती कावेरी कृष्णवेणाजा काव्ये गोदावरी चैव माहेन्द्री नर्मदा तथा नदा जाता नद्या सर्वा तथा पराः पृथिव्यां यान्ति दाने करसतानि दानि वै सर्वे समुद्राः सर्वत्र दानि हे मे नम विधान अमर्त्या अमर्त्यम वैश्वानरं चैत्रविद्यायते। करकलित कपालः कुंडली दंडपाणि तरुणतिमिरनील व्यालयज्ञ पवेते कृत समय सपर्यात्। भैरवं मावाहयामि स्थापयामि मनोज्योतिर्गदामाजदेवतां नमस्कारान् निवेदयामि ध्यानार्थे सर्वपूजारार्थे गन्धाजतपुष्पाणि समर्पयामि। एकतन्त्रैः सम्पूज्य देवस्य तवा सवितोः प्रगवेतेन। पादयोः पाद्यं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, मुखे आत्मनीयं समर्पयामि, सर्वाङ्गे स्थानीयं समर्पयामि, स्नानाङ्गपुनरात्मनीयाजलं समर्पयामि। पञ्चामृतस्नानां सोदे देववकारिता पञ्चामृतं मयानीतं भयोदधे घृतं मधं सर्गराजा समायुक्तं स्नानार्थं पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानाङ्गशुद्धात्मनीयं जलं समर्पयामि। ॐ ॐ सुजातो ज्योतिगामरुधमा यद्विभावलो सुजातो ज्योतिगामरुधमा अग्ने विश्वरूपगो साम्यय स्वविभावसो। वस्त्रं परिधापयामि, वस्त्राङ्गात्मनीयं जलं समर्पयामि। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यज्ञहजं पुरस्तादायुष्यमग्रं प्रतिमञ्जसभ्रां यज्ञोपवीताङ्गात्मनीयं जलं समर्पयामि। ओम मा उपास्मै गायता नरः भवनामा इन्द्रवे अभिदेवा। उत्तरीय वस्त्रं समर्पयामि, उत्तरीयाङ्गात्मनीयं जलं समर्पयामि। ओम त्वां गन्धर्वाः इन्द्र त्वां बृहस्पतिः त्वामो भजे अजानमि मदन्तर प्रिया अलोकदा अतोगदभानवो प्राणविषयामति ओघरीः प्रतिमोदवां प्रभवदेः प्रदोवरेः स्वारिवलैर्वरिद्भिरुधा काण्डात्काण्डात्प्ररोहन्ते परुघः परुघपरि एवानो दुर्वे प्रतनुदाद्रेण दधे। नमो बिर्विरे च नमदिने च नमो बर्मिणे च वरूधिने च नमः सुताय च सुतदेहाय च नमो द्वन्द्व्याय च अनन्याय च हिरिव भोगैः। सुगन्धिं उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतां जजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामृतः। नैवेद्यं कृता संस्थापयेता धूपदीपं प्रदर्शयेता धूरति धूर्वधूर्वन्तं धूर्वदं ज्योस्वां धूर्वदिदं धूर्वयं वयं धूर्वामहादेव नाम शिवमिदमं अविदमं सुजदमं देवभूतमं चन्द्रमा मनसो जातजोः दुर्जो अजायत श्रोत्राद्वायु च प्राण च मुखात्। ओम हस्तप्रक्षालनं नैवेद्यं वृतो निधाय धूपदीपो नैवेद्यं निवेदयामि। ओम नाभ्या आसेदन्तरिक्षगो श्रेष्ठोजोः तां प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, ओम समानाय स्वाहा। मध्ये मध्ये पानीयमुत्र समर्पयामि। सुनाते अगोंसो मरुखावरहो गन्धतेशो मम ममदायरसो अश्रुतः। समर्पयामि फलं मया देवताभिदं मे सबलावामि भवे जन्मनि जन्मनि फलं महादिव्यं नागवल्ली मेलादचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यता। ताम्बूलपत्रं समर्पयामि दक्षिणां निवेदयामि दिशां दक्षिणां यानि कानि च पापानि जन्मान्तरविधानि कर्पूरनीराजनाम्। इदगो हवे प्रजराम अधो ददवे रघो सर्वागो सदाय आत्मधनि प्रजासनि पशुधनि लोकधान्य भयधनि प्रजां बहुलां मे करोत्वान्नां भयोरेतो अस्मात् गर्भसम्भूतं कर्पूरेण प्रदीपितं मारार्तिकं कुर्वे जलेन शीतलीकरणं पुष्पैः देवाभिवन्दनं हस्तैः देवाभिवन्दनं मारार्तिक्यग्रहणं हस्तप्रक्षालनं मन्त्रपुष्पाञ्जलिः हस्तानि धर्माणि प्रथमान्यासन्नादेहनाकं महिमानादयन्द्रपूर्वे साध्याः शान्ति चरणकमलेषु मन्त्रपुष्पाञ्जलिं समर्पयामि प्रार्थयेत्। रक्षागणाध्यक्ष रक्षत्रैलोक्यरक्षकः भक्तानां भयङ्करता समर्पयामि यथा प्रार्थयेत्। ॐ गजाननं भूतगणाभिसेवितं भवेत्पदाम्बुफलचारुभक्षणम् उमासुतं लोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् तं वैष्णवे शक्तिरनन्तवीर्याभिस्वज्रवेदां परमात्माया सम्मोहितां वेदवासवेता त्वं वै प्रसन्ना भुवि नमो नमस्ते स्फटिका प्रभाय सुश्वेतहाराय सुमङ्गलाय सुपादहस्ताय जटाजलाय जलाधिनाथाय नमो आसपारे नमस्तुभ्यां पद्मिनी जीवनाय यावत् कर्म समाप्तिश्च देवालं स्फटिकसदृशं कुण्डलोद्भासिवक्त्रं दिव्याकल्पैर्नवमणिमयैः किङ्किणैनो पुराढ्यै दीप्ताकारं विजलवदनं सुप्रसन्नं महेशं हस्ताभ्याभ्यां वटुकमनिशं शूलखड्गौ दधानम् उद्यद्भास्करसन्निभं त्रिनयनं रक्ताङ्गराजस्रजं स्मेरास्यं वरदाङ्गपालमभयं शूलं दधानं करैः नीलग्रीवमुदारभूषणयुतं सीतांशुकुण्ड खण्डोज्ज्वलं बन्धुकारुणवाससं भयहरं देवं सदा भावयेत्। ध्यायेत् त्रैलोक्यकान्तं शशिसकलधरं मुण्डमालं महेशं दिगवस्त्रं पिनकेशं डमरूतं सृणिं खड्गशूलं दधानं नागं घण्टाकपालं करसरसि रुहैर्बिभ्रतं भीमदण्डं सर्पाकल्पं त्रिनेत्रं मणिमयविलसत् किङ्किणेनोपुराढ्यां सात्विकं ध्यानमख्यातं चतुर्वर्गप्रदायितं राजसं कार्यसुपदं तामसं शत्रुनाशनं ध्यात्वा जपे सुसंहृष्टः सर्वान् काममवाप्नुयात् आयुरारोग्यमैश्वर्य सर्वार्थं विनियोजयेत्। ओम अस्य श्री, हाँ चलिए चढ़ा दीजिए भगवान जी को। अनेन पूजनेन गणपत्यादि बटुकान्तावाहित देवताः प्रयन्ताः। आम् अथ कवचम। हाँ ध्यान हो गया, न्यास होगा। चलो ओम अस्य श्री बटुक भैरव नामाष्टक शतकस्यावद्धार स्तोत्र मंत्रस्य बृहदारण्यको नाम ऋषिः श्री बटुक भैरवो देवता अनुष्टुप् छन्द हरें बीजं बटुकायेति शक्तिः प्रणवः कीलकम् अभीष्टकर्म सिद्ध्यर्थे यजमानानां कल्याणार्थे। जपे पाठे विनियोगः। ॐ ह्रीं ह्रौं नमः शिवाय। करकलितकपालः कुण्डले दण्डपाणे तरुणविमिरनीलाध्यालयज्ञोपवीति। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालश्च क्षेत्रदाशत्रियो विराट मुस्मानवासी मान्दान्ते रक्तवापानभासिद्धा सुददासदसेवितः अविनालकालशमनः कामकाशातनोकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि गन्धाले धूम्रलोचनः भैरवीनाथो धनदोधनः नीच धनवान् दिवानवान् नागहारो नागपाशो व्योमकेश कपालभेद काला कपालमाली च कमनीय कलानिधि त्रिनोदरोदरन्नेत्र ऋषिकीव्याद्लोकपः त्रिनेत्रतनयोटिम्बा शान्ता धारकः भूताध्यक्ष पशुपति भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौर्य हरिणः पाण्डुलोचनः प्रशान्तः सान्निध्यः सिद्धः शङ्करं प्रियबान्धवः शमोदय निरेशः जानचतुर्थपोमयः अष्टाधारः तदाधारः सर्वयुक्तः सगीतकः। ब्रह्मणोपहनस्तम्भे मानलक्षोभणतथा शुद्धो नीलाञ्जनप्रभ्यो प्रत्यामुण्डभूषितः बलिभुक् बलिभुक् नागो भागो पराक्रमः सर्वावतारिणो दुर्गो निवेदितः। विष्णुदेवहि नाम्ना भैरवस्य महात्मना। ॐ कवचम्। ओम अस्य श्री बटुक भैरव कवचस्य भैरव ऋषिनुक्तं छन्दः बटुक भैरवो देवता मम सर्वाणि जपे न्यासे जपे विनियोगः। आं देव्यो वाच भगवान् सर्ववेत्तात्वं देवानां प्रीतिकारकं भैरवं कवचं ब्रूहि यदि चास्ति कृपामयि प्राणत्यागं करिष्यामि यदि नो कथयिष्यसि। सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। उवाच कवचं तस्य देवदेवो महेश्वरः महादेव उवाच कवचं मृडकस्येदां ऋणवन्त्रकालनभे चण्डिके तत्र दैव वटुकस्येदरूपका शङ्कवर्णादुदीयो वा वटुकस्य प्रभेकरः आवधारणो नाम भैरवः परिकीर्तितः प्रवक्ष्यामि समासेन धनुर्भगससिद्धये। आं प्रणवं कामदं विद्यालञ्च बीजं दशतिरा बटुकायेति विज्ञेयो महापादगदाजरम् आवधारणायेति आवधारकं कुलद्वयं महेशानि मोहनं परिकीर्तितम् बटुकाय महेशानि जपनं परिकीर्तितम् लज्जाबीजं सा विद्यां मुक्तिदं परिकीर्तितम् द्वाविंशत्यक्षरो मन्त्रक्रमेण जगदीश्वरी ॐ त्रिपादो नित्यं नाटुदेशके बटुकं पादहृदये नाभौ वा धारका। खड्गं च सहितौ देवो नित्यं भैरवः। ॐ ह्रीं बटुकाय सुखदं सर्वाङ्गे सर्वदा। ॐ ह्रीं कालपाशयोः पादो कण्ठदेशे तु भैरवः दण्डपाणे यमूले भैरवी सहितः। ॐ ह्रीं भैरवं पादो अष्टादशभिः सह। ॐ ह्रीं विश्वनाथः सदा पातु सर्वाङ्गे सर्वदा। ॐ ह्रीं अन्नपूर्णा पातु अवसानचण्डिका अल्पाङ्गं शिरः पातु ललाटे गुरुभैरवः चण्डभैरवः हृदयमत्तकः पातु कपाली वायुग्मके नाभौ भीषणः पातु लिङ्गे भैरवः हसबीजं पादयुग्मे गृहं दशभैरवयोः प्राणापानौ समाने च उदानं जानमेव च प्राणिनां द्वारा मूलदेशो समन्तः प्रणवः पातु सर्वाङ्गे लज्जाबीजं महाभयं यदि देवी कवचं भैरवस्य प्रियदा तदवयं स्वयं देवे नमः। या प्रयत्ने कवचं सदानन्दमयो भूत्वा लभते परमं फलम्। यजेनं धारयति देवी जलमध्ये अग्निमध्ये भक्तियुक्तेन मनसा कवचं पूजयति कामतुल्यस्तु धारेणां निपुणां च यमो यमः तस्य पादाम्बुजं भैरवः तस्य मूर्ति विलोके कुबेरो अस्य विज्ञानमात्रेण सर्वसिद्धिर्नरस्य इदं कवचम् अज्ञात्वा योजयेत् बटुकं नरः प्राप्नोति फलं तस्य परेश नरकं विदिवे मन्त्रत्रयं लिप्त्वा दिव्यं जायते यलोके महारोगी शरीरेण प्रवृत्तः। भूत्वा कर्माटी भवेत् एवं विद्याय पूज्याय शान्ताय निर्वाणने योगध्यापरिक्षेभ्य लक्ष्मीपुत्रं रत्नादिधनान्यादि सम्पदा देवराजसेव्यमान पावनान्बन्धजालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगविन्दवन्दितं दिगम्बरं शिखाशिखापुरादिनाथकालभैरवं वरे भानुकोटिभास्वरं भवाभिधारकं वरं नीलकण्ठमेन्ददाटदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं शूलटङ्कपाददण्डपाणिवाधिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीम विक्रमं प्रभं विचित्रताण्डवप्रियं काशिकापुरादिनाथकालभैरवं भैरवं भजे भुक्ति मुक्तिदायकं प्रशस्तचारु विग्रहं भक्तवत्सलक्षितं समस्तलोकविग्रहं विनिक्वणं मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भैरवं भजे धर्मसेतुपालकं धर्ममार्गनाशनं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपादशोभिताङ्गमण्डलम् काशिकापुराधिनाथकालभैरवं भजे धर्मपादुका प्रभाभिरामपादयुग्मकां नित्यमद्वितीयमेतदैवतं निरञ्जनं नित्यदर्पणाकरं करालदण्डमोक्षणां काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रसाधनं सिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहधन्यलोककोपतापनाशनं ते प्रयान्ति कालभैरवाङ्गसन्निधिं ध्रुवं वाराणस्यां भैरवो देवा ॐ देवराजसेव्यमान पावनान्त्रिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरं नारदादियोगवृन्दवन्दितं दिगम्बरं विकासिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाधिकारकं परं नीलकण्ठवेन्दुदातदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटण्डपासदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं विक्रमं प्रभुं विचित्रताण्डवप्रियं शिकाशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रसन्नचारुविग्रहं भक्तवत्सलं सुतं समस्तलोकविग्रहं विनक्वणं मणेङ्गहेमगिङ्गडीलसत्कटिं शिकाशिकापुराधिनाथकालभैरवं धर्मसेतुपालकं धर्ममार्गनाशकं धर्मपाशमोदकं सुधर्मदायकं विभुं स्वर्णवर्णशेषपादशोभिताङ्गमण्डलं शिकाशिकापुराधिनाथकालभैरवं भजे रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिण्डमैदिकं निगम करालदण्डमोक्षणं पुराधिनाथकालभैरवं भजे अष्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनं कालदायकं भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोभकं विधं श्रीनिवायकोविदं पुरातनं जगत्पतिं विकासिकापुराधिनाथकालभैरवं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधकं लोककोपतापनाशनं ते प्रयान्ति कालभैरवासन्निधिं सेव्यमानपद्मनाद्रिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरं नारदादियोगवृन्दवन्दितं दिगम्बरं पुराधिनाथकालभैरवं भजे कालभैरवास्करं भवाभिधारकं परं नीलकण्ठमेत्यार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षरमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे मुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलस्थितं समस्तलोकविग्रहं विनिक्वणं मनोज्ञहेमकिङ्किणील। विलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं धर्ममार्गनाशकं धर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुका प्रभाभिरामपादयुग्मकां नित्यमर्षदीयदैवतं निरञ्जनं मृत्युदर्पणासनं करालदण्डमोक्षणं श्रीकाशिकापुराधिनाथ कालभैरवं भजे अट्टहास भिन्न पद्मजाण्डकोश सन्ततिं दृष्टिपाशनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कालमालिकाधरं श्रीकाशिकापुराधिनाथ कालभैरवं भजे भूतशङ्कनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नेतिमार्गकोविदं पुरातनं जगत्पते श्रीकाशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं प्रेरयन्ति कालभैरवाङ्गसन्निधिं ध्रुवाराणस्यां भैरवो देव संसारभयनाशनम् अनेकजन्मकृतं पापं स्मरणेन विनश्यति। ॐ देवराजते प्रमाणभावनादिपङ्कजं व्यालयज्ञहोत्रमेन्दुदेवं कृपाकरं नारदादियोगवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे आनुकोटिवातरं भवाति सारकं परं नीलकण्ठमेक्षुतार्थदायकं त्रिलोचनं काशिकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथ कालभैरवं भजे शूलदण्डपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुरादिनाथ कालभैरवं भजे मुक्तिमुक्तिदायकं विग्रहं भक्तवत्सरं समस्तलोकविग्रहं विक्वणं मनोज्ञ हेम किङ्किणीलसत्कटिं त्रिकाशिकापुरादिनाथ कालभैरवं भजे हेतुपालकं धर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं त्रिकाशिकापुरादिनाथ कालभैरवं भजे रत्नपादुकाभिरामपादयुग्मकं नृत्यमद्वितीयमेकदैवतं निरञ्जनं मृत्युदर्पणासनं करालमोक्षणं त्रिकाशिकापुरादिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोतसन्तते दृष्टिपादनष्टपापजालमुग्रसाधनम् अष्टसिद्धिदायकं भवानमौलिकन्धरं त्रिकाशिकापुरादिनाथ कालभैरवं भजे साधङ्गनायकं विशालकीर्तिदायकं काशिवासलोकपुण्यपापशोधकं विभुं नीति मार्ग कोविदं पुरातनं जगत्पतिं श्रीकाशिकापुरादिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोह दैन्यलोभकोपतापनाशनं त्रेयान्ति कालभैरवान् सेव्यमान पावनाद्रिपङ्कजं ज्वालयज्ञसूत्रमेन्दुशेखरं कृपाकरं नारदादियोगवृन्दवन्दितं दिगम्बरं त्रिकाशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाधितारकं परं नीलकण्ठमेक्षितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं त्रिकाशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभो विचित्रताण्डवप्रियं त्रिकाशिकापुराधिनाथ कालभैरवं भजे मुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलस्कृतं समस्तलोकविग्रहं विनिक्वणं मनोज्ञे त्रिकाशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं पालकं धर्ममार्गनाशनं धर्मपाशमोचकं सुधर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं त्रिकाशिकापुराधिनाथ कालभैरवं भजे रत्नपादुका प्रभाविरामपादयुग्मकं नित्यमद्वितीयमेकदैवतं निरञ्जनं मृत्युदर्पणासनं करालदण्डमोक्षणं त्रिकाशिकापुराधिनाथ कालभैरवं भजे। दृष्टिपादनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं विशालमौलिकाधरं काशिकापुराधिनाथकालभैरवं भजे। भूतशन्तनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपादशोधकं विभं निर्मार्गशोभितं पुरातनं जगत्पते काशिकापुराधिनाथकालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोकोपतापनाशनं कालभैरवं विसन्निधिं ध्रुवाराणस्यां भैरवो देव संसार भयनाशनम् अनेकजन्मकृतं पापं स्मरणेन विनश्यति। ॐ अनेन पाठाख्येन कर्मणा श्री भवान् कालभैरव प्रीयतां नमः। ॐ ह्रीं हृदयाय नमः। ॐ शिरसे स्वाहा। ॐ शिखायै वषट्। ॐ कवचाय ॐ। ॐ एतत्रयाय वौषट्। ॐ अस्त्राय फट्। कपाला कुण्डली दण्डपाणे तरुणदिव्यनीला ध्यानयज्ञोपवीति चतुसमय समर्याल वेदवेक्षेण जयति बटुकनाथा सिद्धिदासायकाना महामाये सर्वशक्ति स्वरूपिणि चतुर्वर्गस्त्वयि नस्तस्मान् मे सिद्धिदा भव। अविघ्नं कुरु माले त्वां गृह्णामि दक्षिणे करे तपकाले सिद्ध्यर्थं प्रसीदा मम सिद्धै अक्षमालाधिपतये नमः। सुसिद्धिं देहि देहि सर्वमन्त्रादसाधनि साधय साधय सर्वसिद्धिं परिकल्पय हे स्वाहा। अक्षमालिकायै नमः। बटुकाय नमः। ओम। जलमादाय ॐ अनेन बटुकभैरव महामंत्र कार्य सिद्धि मंत्र जपाख्येन कर्मणा तेन श्री बटुकभैरव प्रीयतां नमः। ॐ नहि स्पशमावेदान्यान्यामसमाद्वैश्वा पुर एतारामगणे देवाः वाराणस्यां भैरवो देवा संसार भयनाशनम् अनेकजन्मकृतं पापं स्मरणेन विनश्यति। विष्णवे नमः विष्णवे नमः विष्णवे नमः शक्राय नमः। जिन हम भक्तों का नाम गोत्र इत्यादि पूर्व में संकल्प के समय छूट गया था, आप सभी भक्तों के नाम गोत्र आदि पुनः हम तक पहुंच चुके हैं और उन नाम गोत्र के संकल्प के द्वारा आप सबको आशीर्वाद प्राप्त हो। अध्याय पूर्वोच्चारित सर्वप्रथम 108 भैरव पाठ पूजा में काल भैरव अष्टक पाठ पूजा में सम्मिलित लोगों के निमित्त ओम अध्याय पूर्वोच्चारित एवं विधिग्रह गुणगण विशेषण विशिष्टायां पुण्यायां थौ श्रीमान श्रीमतः वत्स गोत्रोद्भवस्य मोनिका पांडे नामधेयस्य यजमानस्य कुशल गोत्रोद्भवस्य कृषिमा मेहरा नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य अमित नाइक नामधेयस्य यजमानस्य भद्रा गोत्रोद्भवस्य पुनीत कुमार नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य आदित्य गुप्ता नामधेयस्य यजमानस्य नागुली गोत्रोद्भवस्य सत्य संतोष साई एकनाथ नामधेयस्य यजमानस्य नागाली गोत्रोद्भवस्य राजेंद्र प्रसाद नामधेयस्य यजमानस्य कृति गोत्रोद्भवस्य दुलारी ठक्कर नामधेयस्य यजमानस्य धनुंजय गोत्रोद्भवस्य पूजा मैत्रेयी रुद्रराजु नामधेयस्य यजमानस्य तलवार गोत्रोद्भवस्य परमजीत सिंह नामधेयस्य यजमानस्य कुशवाहा गोत्रोद्भवस्य गायत्री एवं अवनी नामधेयस्य यजमानस्य वशिष्ठ गोत्रोद्भवस्य अर्चना शेषगिरी नामधेयस्य यजमानस्य कश्यप गोत्रोद्भवस्य कनुप्रिया श्रीवास्तव नामधेयस्य अस्माकं सह कुटुम्बानां सपरिवाराणाम् आयुक्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुष्य आरोग्यता समकल मनोवांछा फल सिद्ध्यर्थं श्री काल भैरव पाठादि कर्म फल प्राप्तिरस्तु। पुनः 11,000 काल भैरव कार्य सिद्धि जब पूजा में सम्मिलित यजमानों के जिनके नाम गोत्र आदि छूट गए हैं, आप सभी का नाम गोत्र उच्चारित होने जा रहा है। अद्यात् पूर्वोच्चारित एवं विधिग्रह गुणगण विशेषण विशिष्टायां पुण्यायां तौ श्रीमां श्रीमतः मुनिगोनुकुला गोत्रोद्भवस्य श्रवण कुमार पोरेड्डी नामधेयस्य यजमानस्य सकुटुम्ब सपरिवारस्य कश्यप गोत्रोद्भवस्य शनि देवानानी नामधेयस्य यजमानस्य पगड़ी पाला गोत्रोद्भवस्य श्राव्य पथी नामधेयस्य यजमानस्य सकुटुम्ब सपरिवारस्य आयुक्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुष्यारोग्यताभिवृद्ध्यर्थं समस्त मनोवांछा फलसिद्ध्यर्थं मनोवांछा फलसिद्धये कार्यसिद्धि महामंत्र जप पूजा फल आशीर्वाद कृपा फल प्राप्तिरस्तु। पुनः कालाष्टमी की पूजा जो 12 मासिक पूजा है उसमें सम्मिलित हो रही है एक यजमान और अद्यात् पूर्वोच्चारित एवं विधिग्रह गुणगण विशेषण विशिष्टायां पुण्यायां तौ श्रीमां श्रीमतः हरिदासा गोत्रोद्भवस्य अविनाश मल्लाधी नामधेयस्य यजमानस्य अस्माकं सह अस्मिन् यजमानस्य सकुटुम्ब सपरिवारस्य सकल कल्याण हेतवे काल भैरव देवता सुप्रीतये प्रत्येक अष्टम्यां पर्वणि श्री कालसी फाउंडेशन नामधेय संस्था द्वारा काल भैरवस्य समर्चनं ब्राह्मण द्वारा सम्पादयिष्ये। ओम जाग्रतो दूरमुदैति दैवान् तदो सुप्तस्य तदैवैति दूरङ्गमञ्ज्योतिगान् शिव संकल्पमस्तु संकल्प सिद्धिरस्तु संकल्प सिद्धिरस्तु सिद्धिर्भवतु संकल्पः। ओम देवानां पूजनं च करिष्ये। ओम इदं विष्णुवेदग्रामे त्रेधानि दधे पदं ओम मा ब्रह्मणे नमः विष्णवे नमः। ओम नमानयति गजनाथदते सुभद्रिकाङ्गाम्बीलवासिनीं मालोजरार्थिगन्धाचतपुष्पाणि समर्पयामि अग्निं धूतां पुरोदधे हव्यवाहमुपब्रुवे देवामासा वैश्वानराय नमः। परमोपचारार्थे गन्धार्घ्यपुष्पाणि समर्पयामि नमस्करोमि। ओम नाभ्यः आसीदन्तरिक्षगुं विष्णोर्द्यौः समावर्ततापद्यां भूमृदिशः ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा। मध्ये मध्ये पानीयम् उत्तरापोषणम् आत्मनीयं जलं समर्पयामि। ब्राह्मणे नमः ऋतुफलां निवेदयामि। ओम ततो हस्ते पुष्पाणि गृहीत्वा ओम चतुर्भिश्च चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां तस्मै होमात्मने नमः। ओम ब्रह्मणे नमः। अनेन पूजनेन मण्डपस्थ देवता सहित कुण्डस्थ देवताः प्रीयन्ताम्। ओम प्रजापतिं मनसा ध्यात्वा ओम स्वाहा इदं ओम इन्द्राय स्वाहा ओम अग्नये स्वाहा ओम सोमाय स्वाहा यदा वा ओमनेन होमेन या यक्षमाण देवताः ताभ्यस्ताभ्यो मया परित्यक्तं गणानन्द्वा गणपतिगं हवामहे प्रियाणान्द्वा प्रियपतिगं हवामहे निधीनान्द्वा निधिपतिगं हवामहे पदममामदानि गर्भधमा स्वाहा। ओम अम्बे अम्बिके अम्बालिके नमानयति गजना सदति स्वकः सुभद्रिकाङ्गां वीरवासिनीं मा स्वाहा। आगृणेन रसावर्तमानो निवेदयन्नमदमदञ्च हिरण्येन सविता स्वाहा। ओम इमं देवादवदगो समर्पं माते घृताय माते जैत्याय माते जागराज्याय इन्द्रेन्द्रियाय मुखे मुद्रमस्यै विष सोमोऽस्माकं ब्राह्मणानागुराजा स्वाहा। ओम अग्निमूर्धादिवः कपत्पते पृथिव्या अयं महापाकुरे काकुसजनपते। ओम अग्निमूर्धादिवः। ब्रह्मणा विषब्राह्मयः सोमं प्रजापतिः तेन तमिन्द्रियं विपानकोदसम्बन्धं। स्वाहा देवताभ्यः स्वाहा ओम प्रत्यय देवताभ्यः स्वाहा ओम गणपत्यादि पंचलोकपालेभ्यः ओम वास्तोस्पतये स्वाहा ओम क्षेत्रपालाय ओम इंद्रादिपालेभ्यः ओम अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सर्वेभ्यः स्वाहा ओम अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सर्वेभ्यः ओम अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते। ओम यथा बाणभ्रायाणां कवचं मारिकं भवेत् तद्देवभातानां उत्तरोत्तर वृद्धिरस्तो हस्ते जलं गृहीत्वा अद्य महावटुकभैरव महामन्त्रस्य वटुकभैरवदेवताः हवने विनियोगः। ओम बम बटुकाय हृदयाय नमः, ओम बम बटुकाय विरहे स्वाहा, ओम बम बटुकाय आदिकाय हृदय, ओम बम बटुकाय कवचाय, ओम बम बटुकाय निरप्रियाय वरुणाय, ओम बम बटुकाय करकल्लिकपालः कुण्डले दण्डपाणे ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय ओं स्वाहा। ओम स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय बटुकाय गुरु बटुकाय ह्रीं ओं ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकाय वरधारणाय गुरु बटुकाय ह्रीं ओं स्वाहा। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम। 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 धारणाय कुरु बटुका ह्रीं ओम। ओम ह्रीं बटुकायावत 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 धारणाय कुरु बटुका ह्रीं ओम स्वाहा। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम स्वाहा। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम स्वाहा। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम स्वाहा। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम स्वाहा। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम स्वाहा। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम स्वाहा। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम। ओम ह्रीं बटुकायावत धारणाय कुरु बटुका ह्रीं ओम स्वाहा। यथा बाणप्रहाराणां कवचं वारिकं भवेत्। शान्तिरस्तु भोक्तिरस्तु तुष्टिरस्तु उत्तरोत्तर वृद्धिरस्तु। ओम ह्रीं भैरवो भूतनाथ भूतात्मा भैरव। स्वाहा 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 कमनीय स्वाहा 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 शुद्धो नीलांजन प्रज्ञो मध्यः मण्डपतितः बलिभं बलिभं नाथो बालो बाल पराक्रमः स्वाहा स्वाहा सर्वसिद्धि प्रदो वैद्या प्रभो विष्णुर्देव महे स्वाहा यथावाण प्रहाराणां गौजं वारिकं भैरवदानां शान्तिर्भवतु शान्तिरस्तु पुण्यरस्तोत्तरोत्तर वृद्धिरस्तु। ॐ श्री रुरुभैरवाय स्वाहा। ॐ श्री चण्डभैरवाय। ॐ श्री उन्मत्तभैरवाय। ॐ श्री क्रोधनभैरवाय। ॐ श्री भीषणभैरवाय। ॐ श्री असिताङ्गभैरवाय। ॐ श्री कपालभैरवाय। ॐ श्री संहारभैरवाय। ॐ काश्यामृतानां षोडशभैरवाय। ॐ काश्यामृतानां द्वित्रिंशत् भैरवाय। ॐ श्री काश्यामृतानां चतुर्षष्ठ भैरवानां। ॐ काश्यामृतानाम् अष्टोत्तरशतभैरवाय स्वाहा। ॐ काशी विश्वेश्वराय। ॐ अन्नपूर्णादेव्यै। ॐ गङ्गादेव्यै। ॐ समस्तकाशितदेवताभ्यः। ॐ रेणुकादेव्यै। ॐ समस्तमातृभ्यः लक्ष्मीनारायणाभ्यां उमामहेश्वराभ्यां वाणीहिरण्यगर्भाभ्यां अजयपुरन्दराभ्यां ॐ इष्टदेवताभ्यः ॐ कुलदेवताभ्यः ॐ ग्रामदेवताभ्यः ॐ स्थानदेवताभ्यः ॐ वास्तुदेवताभ्यः ॐ सर्वेभ्यो देवेभ्यः ॐ सर्वाभ्यः देवीभ्यः। ओम अग्ने नायासुपाधाराये अस्मान् विश्वानि देववायुनानि विदवान्ना यो योध्यस्मज्जोराण्मे न भो इष्ठां ते नाम उक्ते विधेम। स्वाहा सुधायुताग्ने विश्वानराय नमः। सर्वोपचारार्थे गन्धाक्षत पुष्पाणि समर्पयामि। स्विष्टकृत होमः अग्नये स्विष्टकृते स्वाहा। इदमग्नये स्विष्टकृते ॐ भो स्वाहा। ॐ भो स्वाहा। ॐ स्वाहा। स्वाहा। समर्पयामि। सर्वकल्याणकर्ते पूर्णाहुत्यै नमः। श्रीफलसहिता सूर्यां समुत्थाय ॐ मातौ पूर्णा सर्वेतारः पदतो पूर्णा वसुरे भाविकरेणा भाइकमूर्षघोषतक्रतो स्वाहा। इदं पूर्णाहुत्यै नमः। वसोर्धारहो महावसो भविद्रमति शतधारं वसो भविद्रमति सहस्रधारं तत्त्वा सविता पुरातु वसो भविद्रेण शतधारेण सुवाकाधुक्षा स्वाहा। वसुभ्यो अग्नेः प्रदक्षिणे कृत्यायानि काञ्च पापानि जलवान् जातानि सर्वान् नश्यन्तु। आत्मधनि प्रजाधनि वसुधनि लोकधान्यभयधनि करोत्वान्नां पयोरेतो अस्मासु धत्ता। नीराजलं सन्दर्शयामि जलेन शुद्रीकरणं पुष्पैः देवाभिवदनहस्तैः देवाभिवदनमारार्तिक्य ग्रहणहस्तप्रज्ञानं मन्त्रपुष्पाञ्जलिः जले राजन्यमाया शान्ता देवातानि धर्माणि ते हनाकं महिमानः सजन्नपूर्वेदाभ्याः शान्ति देवा। चरणकमलेषु मन्त्रपुष्पाञ्जलिं समर्पयामि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं तुलेश्वराय मया देवा। अनेन यथाशक्तिकृत होमादिकर्मणः तेन श्रीसाम्बसुलासादेन श्री कालभैरव प्रीयतां शिवार्पणमस्तु। यजमानों को आशीर्वाद प्रदान करें। आज की पूजा में सम्मिलित सभी यजमानगण इस दिव्य पूजा अनुष्ठान में सम्मिलित हुए। आप सभी भगवान श्री काल भैरव के कृपा पात्र हों। बाबा भैरवनाथ के देवालय में आपके नाम और गोत्र से संकल्पित हो भगवान का दिव्य समर्चन अलंकार भी संपन्न हुआ है और भगवान के सन्निधि में 108 पाठ, 11,000 जप तथा तंत्रोक्त भैरव महाहोम संपन्न हुआ। आप सभी आशीर्वाद के पात्र हैं। सभी ब्राह्मणों के द्वारा आशीर्वाद आप ग्रहण करें। ओम मनोवांछा फलसिद्धिरस्तु, उत्तरोत्तर वृद्धिरस्तु, सकल मनोरथ सिद्धिरस्तु। बाबा काल भैरव आप सबका कल्याण करें। हमारे साथ इसी प्रकार से जुड़े रहें काशी अर्चन फाउंडेशन के साथ, हमारी नाना विध की पूजा सेवाओं के साथ। जय जय विश्वनाथ। बाबा काल भैरव आप सबका कल्याण करें। हर हर महादेव।